वीरः हनूमान् विजयध्वजः। पाण्डवाः कौरवैः सह प्रवृत्तायां द्यूतक्रीडायां पराजयं प्राप्य वनवासं कुर्वन्तः आसन्। द्रौपदी भीमेन सह वनविहारं कुर्वती विशाले कस्मिंश्चित् प्रदेशे उपविश्य दूरतः दृश्यमानस्य हिमगिरेः सौन्दर्यम् आस्वादयन्ती आसीत्। तस्मिन् समये अकस्मात् महान् वायुः उत्पन्नः। तदा किञ्चित् अपूर्वं पुष्पम् आगत्य द्रौपद्याः अङ्के पतितम्। तस्य पुष्पस्य सुगन्धः सर्वत्र प्रसृतः। तस्य पुष्पस्य दलानि नितरां सुन्दराणि आसन्। तत् पुष्पं किञ्चित् अपि म्लानं न आसीत्। तस्य पुष्पस्य नाम सौगन्धिका इति। कुबेरस्य नगरे अलकापुर्यां मानससरोवरम् अस्ति। मानससरोवरसम्बन्धे दलसरोवरे दिने एकमेव सौगन्धिका पुष्पं विकसति। कुबेरः प्रतिदिनं पुष्पकविमानेन कैलासं गत्वा सौगन्धिकापुष्पेण शिवपूजां करोति। पूर्वदिने येन पुष्पेण अर्चितं तत् पुष्पं स्वनगरं नयति च। तदेव सौगन्धिकापुष्पं वायुवेगकारणतः पुष्पकविमानतः अधः पतत् द्रौपद्याः अङ्के पतितम् आसीत्। द्रौपदी तत् पुष्पम् आश्चर्येण पश्यन्ती भीमम् उक्तवती, एतादृशं नूतनं पुष्पम् आनीय ददातु इति। भीमः एतत् अङ्गीकृत्य गदां स्कन्धे आरोप्य प्रस्थितवान्। सः सौगन्धिकापुष्पम् अन्विष्यन् हिमालयस्य समीपस्थं कदलीवनं प्रविष्टवान्। तस्मिन् कदलीवने हनूमान् वृद्धवेषेण कस्यचित् कदलीवृक्षस्य मूलम् अवलम्ब्य उपविष्टवान् आसीत्। हनूमान् पादौ प्रसार्य उपविश्य रामनामस्मरणं कुर्वन् आसीत्। तस्य दीर्घं पुच्छं बहुदूरं यावत् मार्गस्य अवरोधपूर्वकं पतितम् आसीत्। भीमः तत् वानरस्य पुच्छम् इति ज्ञातवान्। नितरां गर्वितः सः तत् पुच्छम् अतिक्रम्य गन्तुं न इष्टवान्। परितः दृष्टवान् भीमः। रामनामस्मरणं कुर्वन् हनूमान् दृष्टः तेन। हनूमन्तं दृष्ट्वा भीमः पादेन सशब्दं भायितवान्। हनूमान् तु एतत् सर्वं ज्ञात्वा अपि तिरस्कारभावं प्रदर्शयन् रामनामस्मरणे मग्नः आसीत्। तदा क्रुद्धः भीमः कोपेन उक्तवान्, आये वृद्धवानर, किमेतत् भवतः कार्यम्? पुच्छं स्वेच्छया प्रसारयन् मार्गस्य अवरोधं कुर्वन् अस्ति खलु भवान्? मार्गतः पुच्छम् अपसारयतु तावत् इति। तदा हनूमान् श्रान्तः इव दीर्घं निश्वसन् उक्तवान्, वत्स, अहं तु वृद्धः बलहीनः च। मम पुच्छं भवान् एव पार्श्वे अपसार्य गच्छतु। मद्विषयकदयया किञ्चिदिव साहाय्यं करोतु कृपया इति। भीमः गदया पुच्छम् अपसारयितुं प्रयत्नं कृतवान्, किन्तु हनूमतः पुच्छं किञ्चिदपि न अकम्पत। भीमः पुनरपि बलेन हस्ताभ्याम् अपसारयितुम् इष्टवान्, तथापि न किमपि प्रयोजनं जातम्। एतत् दृष्ट्वा हनूमान् पृष्टवान्, वत्स, किमिदम्? नोदनेन मां पीडयन् अस्ति भवान्। वृद्धवानरस्य मम पुच्छम् अपसारयितुम् अपि शक्तिः नास्ति वा भवतः? एवं तर्हि एतादृशः भवान् किं वा महत्कार्यं साधयितुं शक्नुयात्? भवादृशाः युवकाः बहुधा अविचिन्त्य त्वरया कार्ये प्रवर्तन्ते।
तत्रापि प्रियायाः इच्छायाः पूर्णार्थं तु सहसा प्रवृत्ताः भवन्ति, किन्तु भवान् तु तादृशः न खलु इति। एतत् श्रुत्वा क्रुद्धः भीमः अये उन्मत्तप्रलापिन् अलम् अधिककम्पनेन इति उक्त्वा गदया हनूमन्तं बलात् प्रहर्तुम् उद्युक्तः। तदा हनूमान् अहो गदायुद्धार्थं माम् आह्वयन् अस्ति वा भवान्? तारुणे गदायुद्धे अप्रतिमः इति कीर्तिं प्राप्य वार्धक्ये मौनम् उपविशन्तं मां भवान् युद्धार्थम् आह्वयति। भवादृशाः सोदराः यदि स्युः तर्हि अरण्यवासः शरणं स्यात्। अस्तु तावत् मम समीपे अपि एका गदा अस्ति। यथा अहं तथैव सा अपि जीर्णावस्थाम् आपन्ना अस्ति इति वदन् गदां स्वीकर्तुं प्रयत्नं कृत्वा अपि गदाम् अप्राप्नुवन् भीमम् उद्दिश्य वीरसहोदर, गदायुद्धार्थम् आह्वयन् अस्ति खलु भवान्? कृपया मम गदाम् अत्र ददातु। वृद्धः अस्मि अहम्, अतः किञ्चित् साहाय्यं करोतु इति उक्तवान्। हनूमतः गदाम् उन्नेतुम् एव कष्टम् अनुभूतवान् भीमः। तदा हनूमान् मम तारुण्यकाले अन्तःसाररहिता लघुः गदा एव न आसीत्। मम पूर्वजाः तु शिलामय्याः गदायाः एव उपयोगं कुर्वन्ति स्म इति वदन् गदां लीलया उन्नीय भीमस्य शिरसि आशीर्वादार्थं हस्तम् इव स्थापितवान्। किन्तु एतेन एव महती वेदनां प्राप्नुवन् भीमः चीत्कुर्वन् महता कोपेन हनूमन्तं स्वगदया प्रहृतवान्। हनूमान् झटिति उत्थाय स्वगदाम् उन्नीय हुङ्कृतवान्। तदा कदलीवनम् एव कम्पितम् अभवत्। उभयोः अपि गदायुद्धं किञ्चित् कालं प्रवृत्तम्। तावता भीमस्य गदा हस्तच्युता सती पार्श्वे पतिता। एतद् दृष्ट्वा हनूमान् स्वगदाम् अपि पार्श्वे क्षिप्त्वा भुजास्फालनं कृतवान्। मल्लयुद्धसमये भीमेन कश्चन अंशः अवगतः। यदि हनूमान् इच्छेत् तर्हि क्षणमात्रेण मां चूर्णीकुर्यात्, यतः तावत् सामर्थ्यम् अस्ति तस्य। किन्तु गदायुद्धे मल्लयुद्धे च मया अज्ञातान् विविधान् युद्धप्रकारान् आश्रित्य सः गुरुः शिष्यं यथा तथा मां बोधयन् अस्ति इव भासते। मम बोधनार्थम् एव एतत् तन्त्रं हनूमतः इति आलोचितवान् भीमः। एवं चिन्तयित्वा सः युद्धं परित्यज्य हनूमतः पादौ गृहीतवान्। महानुभाव, भवान् हनूमान् इति इदानीं ज्ञातं मया। अहम् अपि वायुदेवस्य वरप्रसादात् एव जातः कुन्तीपुत्रः धर्मराजानुजः भीमः अहम्। आशीर्वादेन माम् अनुगृह्णातु इति प्रार्थितवान्। हनूमान् वात्सल्येन भीमं हस्तद्वयेन अपि उन्नीय वत्स, आवाम् उभौ अपि वायुपुत्रौ, आवां सहोदरौ इति वदन् अधः अवतार्य प्रीत्या आलिङ्गितवान्। भीमः महान्तं सन्तोषम् अनुभूय उक्तवान्, आर्य, भवतः विश्वरूपं द्रष्टुं तीव्रा इच्छा अस्ति मम इति। वत्स, एतद् द्वापरयुगम्, अतः भवान् विश्वरूपं द्रष्टुं न शक्नोति, तथापि प्रदर्शयामि तावत् इति उक्त्वा शरीरं वर्धितवान्। तस्य शरीरं मेघमण्डलम् अस्पृशत्। आञ्जनेयः उच्चैः गर्जितवान्, एतं शब्दं, एतत् रूपं च द्रष्टुम् अशक्नुवन् भीमः, आर्य, एतत् रूपं द्रष्टुं न शक्नोमि, कृपया विश्वरूपं संहरतु तावत् इति उक्तवान्।
हनुमान् पूर्वतनं रूपं प्राप्य केन उद्देशेन अत्र आगतम् इति भवता न उक्तम् एव इति भीमम् उक्तवान्। भीमः आगमनस्य उद्देश्यम् उक्तवान्। तदा हनुमान् भीमसेन दलसरोवरं केशिनी नाम यक्षी रक्षति। तस्याः अपूर्वं सामर्थ्यं बलसामर्थ्यादिभिः तस्याः सम्मुखीकरणं व्यर्थम् एव। सा यं पश्यति तं मायाजालेन वशीकरोति एव। भवान् तां पश्यतु। यदा भवान् मायाजालेन पतति तदा अहं भवन्तं रामनामोच्चारणेन जागरयामि। तदा जागरूकः भवतु। केशिकी शिवभक्ता, भवान् गमनसमये मम रोमाणि नयतु। यदा सा भवन्तं ग्रहीतुम् आगच्छति तदा एकं रोम पातयतु। ततः शिवलिङ्गम् उत्पद्यते। तदा सा सहस्रनामभिः शिवार्चनं कर्तुम् उद्युक्ता भवति। एवं कुर्वन् उपायेन कार्यं साधयतु इति उक्त्वा पुच्छस्य अग्रभागस्य रोमाणि अपनीय भीमाय दत्तवान्। दलसरोवरं प्रति गमनार्थं मार्गं प्रदर्शितवान् च। केशिकी आगच्छन्तं भीमं दूरात् एव दृष्ट्वा जगन्मोहकम् अपूर्वं रूपं प्राप्य नृत्यं कर्तुं गातुं च उद्युक्ता अभवत्। भीमः नृत्यप्रदर्शनेन गानश्रवणेन च परवशतां प्राप्तवान्। तदा अदृश्यरूपेण आगतेन हनुमता उच्चारितं रामनाम तेन श्रुतम्। एतत् श्रुत्वा भीमः जागरूकतां प्राप्य अग्रे गतवान्। महता प्रयत्नेन अपि भीमं वशीकर्तुम् अशक्नुवती केशिकी घोराकारं प्राप्य भीमस्य पुरतः स्थितवती। भीमः हनूमतः वचनं स्मरन् तस्याः पुरतः एकं रोम पातितवान्। तदा तत्र शिवलिङ्गं प्रत्यक्षं जातम्। लिङ्गं दृष्ट्वा केशिकी महत्या भक्त्या शिवलिङ्गं साष्टाङ्गं नमस्कृत्य स्तोत्रपठनम् आरब्धवती। तस्याः शिवपूजायाः समाप्तितः पूर्वम् एव भीमः दलसरोवरं प्राप्य सौगन्धिकाकमलं समूलम् उत्पाट्य ततः पलायितवान्। पूजां समाप्य केशिकी महता वेगेन भीमम् अनुसृतवती। तस्याः केशाः अग्निरूपं प्राप्य भीमम् आवृत्य अतिष्ठन्। भीमः पुनः रोम पातितवान्। केशिकी पुनरपि शिवपूजायाम् उद्युक्ता अभवत्। एवं तत्र तत्र रोमपातयन् केशिकीं शिवपूजायां प्रवर्तयन् भीमः विशेषक्लेशं विना एव कदलीवनं प्राप्तवान्। भीमः सौगन्धिकापुष्पं हनूमते प्रदर्शयन् उक्तवान्, महानुभाव, भवतः अनुग्रहात् इदानीं मया विजयः प्राप्तः। इतः परं कौरवाणाम् अस्माकं च युद्धं प्रवर्तयिष्यते। तस्मिन् भवता अस्माकं साहाय्यं करणीयम् इति पाण्डवानां प्रतिनिधीभूय अहं प्रार्थयामि इति। तदा हनुमान्, भीम, अहं तत्काले युद्धं तु न करिष्यामि, किन्तु भवतः प्रार्थनां निराकर्तुम् अपि न शक्नोमि। अतः अहं युद्धकाले उपस्थितः सन् भवतः अनुजस्य रथस्य पताकायां निवासं करिष्यामि। भवतः सर्वान् रक्षिष्यामि च। युद्धे भवतां जयत्सु निश्चितः। अतः इदानीं भवान् निश्चिन्तः सन् प्रतिगत्य सौगन्धिकापुष्पं द्रौपद्यै दत्त्वा तां सफलमनोरथां करोतु। सा यदा सीतारूपेण आसीत् तदा मायामृगम् इष्टवती, इदानीं सौगन्धिकापुष्पम् इष्टवती। अतः तां मद्वचनैः वदतु यत् एतादृशीम् अपेक्षा अनुचिता इति। सौगन्धिकापुष्पेण शिवम् अर्चयित्वा प्रसादरूपेण तत् तस्यै ददातु।
शिवार्चनतः भवतः शुभं भविष्यति, ऐश्वर्यं च प्राप्यते। सौगन्धिकापुष्पं कदापि म्लानं न भविष्यति इति उक्त्वा भीमं प्रीत्या आशीर्वादेन अनुगृह्य प्रेषितवान्। भीमः सौगन्धिकापुष्पं नीत्वा द्रौपद्यै दत्त्वा तस्याः द्वारा शिवपूजां कारितवान्। अनन्तरं हनूमतः सन्देशं यथावत् श्रावितवान् च। एतत् श्रुत्वा द्रौपदी क्षणकालं लज्जया मौनं स्थितवती। ततः सा भीमम् उक्तवती, मया सौगन्धिकापुष्पे इच्छा प्रदर्शिता इत्यतः एव खलु भवता तस्य महानुभावस्य दर्शनं प्राप्तम्। ततः एव खलु आशीर्वादः प्राप्तः। अतः यत् प्रवृत्तं तत् सर्वं मङ्गलाय एव इति। तदा भीमः अन्ये पाण्डवाश्च उक्तवन्तः, आम्, भवत्या उक्तम् एव उक्तम् इति। हनूमतः अनुग्रहस्य प्राप्त्या ते सर्वे नितरां सन्तुष्टाः आसन्। पाण्डवाः नियमानुसारं 12 वर्षाणि यावत् वनवासम्, 1 वर्षं यावत् अज्ञातवासं च कृतवन्तः। ततः स्वदायभागं राज्यं प्राप्तुम् इच्छन्तः सन्ध्यर्थं दूतरूपेण श्रीकृष्णं कौरवसमीपं प्रेषितवन्तः च। कृष्णः कौरवसमीपं गतवान्। कृष्णेन उक्तानि हितवचनानि दुर्योधनेन न श्रुतानि। अतः कृष्णदौत्यं विफलं जातं, सन्धिः न जातः। अतः युद्धम् अपरिहार्यं जातम्। कुरुक्षेत्रे रणकाहलाः वादिताः। अर्जुनस्य रथस्य ध्वजस्य पताकायां हनुमान् सूक्ष्मरूपेण निलीय स्थितवान्। कृष्णः अर्जुनस्य सारथिः जातः। उभयोः अपि सैन्ययोः घोरं युद्धं प्रवृत्तम्। सारथिः कृष्णः योग्येन क्रमेण रथं चालयन् समये समये अर्जुनं कार्याकार्यमपि उपदिशन् मार्गदर्शनं कृतवान्। अर्जुनः शत्रुसंहारं लीलया कुर्वन् सर्वत्र विजयं प्राप्य विजयः इति ख्यातिं प्राप्तवान्। कृष्णः विजयसारथिः इति पार्थसारथिः इति च ख्यातः अभवत्। पूर्वं दुःशासनः द्रौपदीं केशेषु गृहीत्वा राजसभां यदा आकृष्य आनीतवान्, तदा भीमः प्रतिज्ञां कृतवान् आसीत् यत् अहं दुःशासनस्य रक्तेन द्रौपद्याः केशान् आर्द्रीकृत्य वेणीं रचयिष्यामि इति। कुरुक्षेत्रयुद्धे भीमः दुःशासनं संहृत्य तदीयं हृदयं विभिद्य ततः रक्तं स्वीकृत्य द्रौपद्याः केशान् लिप्तवान्। तदा द्रौपदी केशालङ्कारं कृत्वा सौगन्धिकापुष्पं धृतवती। युद्धकाले ध्वजे निवासं कृत्वा सर्वेषां रक्षणं कृतवन्तं हनूमन्तं भक्त्या श्रद्धया च नमस्कृतवती। गदायुद्धे भीमः दुर्योधनस्य ऊरुद्वयं भञ्जितवान्। भीमस्य प्रतिज्ञा अक्षरशः पालिता अभवत्। अधर्ममार्गगामिनः कौरवाः समूलं नाशं प्राप्नुवन्। धर्ममार्गानुयायिनः पाण्डवाः च विजयं प्राप्तवन्तः। युद्धस्य अनन्तरं कृष्णः हनूमन्तम् उद्दिश्य, आञ्जनेय, पूर्वं भवान् कौशलेन कार्यक्षमत्वेन च व्यवहरन् दुष्टस्य रावणस्य संहारकार्ये श्रीरामस्य साहाय्यं कृतवान्। इदानीं च कुरुक्षेत्रयुद्धे ध्वजे निवसन् पाण्डवान् सर्वविधेभ्यः अपायेभ्यः अपि रक्षन् धर्मराजस्य साहाय्यं कृतवान्। धर्ममार्गम् अनुसरतां विषये विशेषकृपा भवतः इति मन्दहासपूर्वकम् उक्तवान्। तदा हनूमान् विनयेन, महारथस्य अर्जुनस्य सारथ्यं कुर्वन् भवान् यत् मार्गदर्शनं कृतवान् तेनैव विजयः प्राप्तः। अहं ध्वजे केवलं वासं कृतवान्।
अतः युद्धे मम प्रत्यक्षभागः न आसीत् एव। सर्वं त्रिकालज्ञेन जगत्सूत्रधारेण भवता एव कृतम् इति उक्तवान्। भवान् ध्वजे निवासं कृतवान् यत् तावत् एव अस्मासु धैर्यम् अवर्धयत्। ध्वजः एव विजयस्य हेतुः जातः, अतः एव सः विजयध्वजः इति ख्यातः अभवत् अपि इति उक्तवान् कृष्णः। ततः हनुमान् पाण्डवान् सर्वान् प्रीत्या आशिषा अनुगृह्य पाण्डवानां कृष्णस्य च अनुज्ञां प्राप्य गन्धमादनपर्वतं प्रति गतवान्। प्रशान्ते तस्मिन् परिसरे रामनाम स्मरन् तपसि लीनः अभवत् सः। अनुवर्तते।